अथ श्रीस्वयंवरा पार्वती मन्त्रमाला स्तोत्रम्। ध्यानम्। शम्भुं जगन्मोहनरूपपूर्णम् विलोक्य लज्जाकुलितां स्मिताढ्याम् मधुकमालां स्वसखीकराभ्यां संबिभ्रतीमाद्रिसुतां भजेयम्। हेमाभामतिवागतीतगुणशीलान्तामशिल्पाकृतिम् प्रेमारोहमनोहरां करलसत्कल्याणदामान्विताम् श्यामामीश्वरमुद्यतां वरयितुं त्रैलोक्यसम्मोहिनीं कामापादनकल्पवल्लिमनिशं वन्दे परां देवताम्। बालार्कायुतसुप्रभां करतले प्रोलम्बमालाकुलां मालां सन्दधतीं मनोहरतनुं मन्दस्मितोद्यन्मुखीम् मन्दं मन्दमुपेयुषीं वरयितुं शम्भुं जगन्मोहिनीं वन्दे देवमुनीन्द्रवन्दितपदामिष्टार्थदां पार्वतीम्। करधृतवर्णमाल्या सर्वरत्नाङ्गभूषा निखिलनयनचेतो हारिरूपाग्र्यवेषा भवतु भवदभीष्टप्राप्तये शैलकन्या पुरुषयुवतिवश्या कृष्टिनित्यप्रहर्षा। अथ स्तोत्रम्। बन्धूकवर्णामरुणां सुगात्रां शम्भुं समुद्दिश्य शनैरुपेताम् अम्भोजमृद्वीम् अभिलाषदात्रीं सम्भावये निर्जरदारुकल्पाम्। ह्रीं मन्थराणि चरणाग्रगतिप्रपातेषु आमञ्जुसङ्क्वणितकङ्कणकिङ्किणीनि कामं कुमारि तव तानि शिवे स्मरामि क्षेमङ्कराणि जनकालयखेलनानि योगेन बाल्यवयसो ललितां पुरस्तात् द्रागेव कण्ठविलसत्कनकोर्मिकौघाम् आकम्रणद्धरशनां भवतीं निरीक्षे श्रीकण्ठभामिनि कदा प्रपदीनवेणीम्। गिर्यल्पमुग्धविशदं नवयौवनं धुर्यं विलासमयमक्ष्णि कृशं विलग्ने पर्युच्छ्रितं कुचभरे जघने घनं यत् पर्युत्सुकोऽस्मि सततं जननि प्रसीद। निर्धूतकुण्डलमुदञ्चितघर्मलेशं विस्रस्तकेशमभितश्चलतीक्ष्णान्तम् निर्ध्वानि कङ्कणमुदग्रकुचान्तमन्तः बध्नामि तात गृहकन्दुकखेलनं ते योगेश्वरं प्रचुरभक्तिगिरीशमारात् एकान्तवर्तिनमुपेत्य तपश्चरन्तम् आकाङ्क्षया परिचरिष्णुमनाकुलां त्वां ये केचिदीश्वरि भजन्ति त एव धन्याः। गिर्यात्मजे मदनदाहमहावमान पर्याकुलापुरहरे हृदयं निधाय कुर्यास्तपो विदधती कुशलानि भूभृत् पर्यायपीनकुचकुम्भविशुम्भदङ्गी निध्यायमानसदृशा मुहुरिन्दुचूडम् मध्ये स्थिता रहसि पञ्चहुताशनानाम् तत्तादृशेन तपसा जगदण्डभाजाम् वित्रा त्रिपरिपाहि सदा शिवेनः। योग्यं वटोर्वपुरुपस्थितमात्मभक्तिं दीर्घां परीक्षितुमनुक्षणमाक्षिपन्तम् साक्षाद्गिरीशमवधूय रुषा प्रयाते द्राक्तेन संश्रितपदां भवतीं भजामः। गेहे निजे वर्णदामलसत्कराब्जां व्याहारिनूपुरमुदञ्चितमन्दहासां नीहारुभानुधरमुच्चलिताम्बरीतुं मोहावहां त्रिभुवनस्य भजामहे त्वाम्।
विश्वस्ता हि कङ्कणविलोकनभीतभीतम् प्रत्यग्ररागविवशं मम तं निधेहि उत्स्वेदवेपथुपिनाकभृता गृहीतम् रुद्राणि दक्षिणकराम्बुजमुत्तमाङ्गे दृष्टापहं भवतु भर्तृनखेन्दुबिम्ब स्पष्टानुबिम्बिततनुं विबुधापदां ताम् दृष्ट्वा शुरागरभसोदयशोणकोणम् दृष्टिद्वयं तव करग्रहणे स्थितं नः योगेन वे तव भवानि शिवानि दद्यात् द्रागेव सत्परमपत्रपया निवृत्तम् साकम्पमालिवचनैर्विहिताभिमुख्यम् द्रागुस्मितं पुरभिदा परिरब्धमङ्गम् गत्यानितं बभरमन्थरया सलज्जैः अर्धेक्षणैरसकलाक्षरवाग्विलासैः हृद्यैश्च विभ्रमगुणैर्मदनारिधैर्य प्रस्तारहारिणि शिवे जननि प्रसीद भद्रामुखेन्दुनमनादभिवीक्षणेषु प्रत्युक्तिदानविरमान्नवसत्कथासु उद्वेपनादपि हठात् परिरम्भणेषु पत्युः प्रमोदजननी जननि प्रसीद यं नाथमादिमुनयो निगमोक्तिगुम्भेषु आलक्ष्यतान्तमनसो विमुखी भवन्ति सन्नह्यतेन दयितेन मनोजविद्या नन्दानुभूतिरसिके जननि प्रसीद कल्याणकुन्तलभरं नवकल्पवल्ली पुष्पोल्लसद्बहुलसौरभलोभनीयम् कल्याणदामशशिखण्डमखण्डशोभा कल्लोलितं तव महेश्वरि संश्रयामः त्रिञ्चोलिका तव शिवे निटिलालकानां न्यञ्चत्पटीरतिलके निटिले विभान्ति मञ्जुप्रसन्नमुखपद्मविहारि लक्ष्मी पिञ्छातपत्ररुचिरा हृदि नः समिन्धाम् सम्यग् भ्रुवौ तव विलासभुवौ स्मरामः सम्मुग्धमन्मथशरासनचारुरूपे कृन्मध्यगूढनिहितं हरधैर्यलक्ष्यम् यन्मूलयन्त्रितकटाक्षशरैर्विभिन्नम् कम्रासितासितरुचाश्रवणान्तदीर्घाः बिम्बोकडम्बरभृतो निभृतानुकम्पाः सम्पातु कामयि भवन्तु पिनाकिवक्त्र बिम्बाबुजन्ममधुपाः सति ते कटाक्षाः लग्नाभिराममृगनाभिविचित्रपत्रम् मग्नं प्रभासमुदये तव गण्डबिम्बम् चित्ते विभातु सततं मणिकुण्डलोद्यत् रत्नाणुबिम्बपरिचुम्बितमम्बिकेनः स्थानो सदा भगवतः प्रियतानिधानम् प्राणादपि प्रविरलस्मितलोभनीयम् स्थानीकुरुष्वगिरिजे तव बन्धुजीव श्रेणीसगन्धमधरं धिषणान्तरेणः वन्दामहे कनकमङ्गलसूत्रशोभा सन्दीप्तकुङ्कुमवलित्रयभङ्गिरम्यम् मन्द्रादिकस्वरविकस्वरनादविद्या सन्दर्भगर्भमगजे तव कण्ठनालम् रक्षार्थमत्र मम मूर्धनि धत्स्व नित्यम् दक्षारिगाढपरिरम्भरसानुकूलम् अक्षामहेमकटकाङ्गदरत्नशोभम् लाक्षाविलं जननि पाणियुगं त्वदीयम् जम्भारिकुम्भिवरकुम्भनिभामुरोज कुम्भद्वयीं ललितसम्भृतरत्नमालाम् शम्भोर्भुजैरनुदिनं निबिडाङ्कपाली सम्भावितां भुवनसुन्दरि भावयामः
गर्वापहे वटदलस्य तनूदरान्ते निर्व्यूढभासि तव नाभिसरस्य गाधे शर्वावलोकरुचि मेदुररोमवल्ली निर्वासिते वसतु मे धिषणामराली मच्चेतसि स्फुरतु माररथाङ्गभङ्गी उच्चैर्दधानमतिपीवरता निधानम् स्वच्छन्दरत्नरशनाकलितान्तरीय प्रच्छन्नमम्ब तव कम्रणितम्बबिम्बम् स्यन्दानुरागमदवारिपुरारिचेतः सन्नागबन्धमणिवेणुकमूरुकाण्डम् बन्दीकृतेन्द्रगजपुष्करमुग्धरम्भम् नन्दामसुन्दरि शिवे हृदि सन्दधानाः मुग्धोल्लसत्कनकनूपुरनग्धनाना रत्नाभयोर्ध्वगतया परितोभिरामम् चित्तप्रसूतिजयकाहलकान्तिजङ्घा युग्मम् त्वदीयमगनन्दिनि चिन्तयामः खट्वाङ्गपाणिमकुटेन तदा तदा संहृष्टाग्रयोः प्रणितिषु प्रणयप्रकोपे अष्टाङ्गपातसहितं प्रणतोऽस्मि लब्धुम् इष्टां गतिं जननि पादपयोजयोस्ते हृद्यर्पणं मम मृजन्तु तदा त्वदङ्ग मुद्यद्रविद्युति भवेदिह सानुबिम्बम् उत्तुङ्गदैत्यसुरमौलिभिरुह्यमाना रुद्रप्रिये तव पदाब्जभवाः परागाः दद्याः सुखानि मम चक्रकलान्तरस्था रक्ताम्बराभरणमाल्यधरा जपाभा रुद्राणि पाशसृणिचापशराग्रहस्था कस्तूरिकातिलकिनी नवकुङ्कुमार्ता यत्पङ्कजन्मनिलयं करपद्मशुम्भत् अम्भोरुहं भुवनमङ्गलमाद्रियन्ते अम्भोरुहाक्षसुकृतोत्तरपाकमेकम् सम्भावये हृदि शिवे तव शक्तिभेदम् मन्दारकुन्दसुषमाकरपल्लवोद्यत् पुण्याक्षदामवरपुस्तकपूर्णकुम्भा चन्द्रार्धचारुमकुटा नवपद्मसंस्था सन्देदिवी तु भवती हृदि नस्त्रिनेत्रा मध्ये कदम्बवनमास्थितरत्नडोलाम् उद्यन्नखाग्रमुखरीकृतरत्नवीणाम् अत्यन्तनीलकमनीयकलेवरां त्वाम् उत्सङ्गलालितमनोन्यशुकीमुपासे वर्तामहे मनसि सन्दधतीं नितान्त रक्ताम्बराभयविराजिकरारविन्दाम् उद्वेलमध्यवसतिं मधुराङ्गिमायां तत्त्वात्मिकां भगवतीं भवतीं भजन्तः शम्भुप्रियां शशिकलाकलितावतंसां सम्भाविता भयवरां कुशपाशपाणिम् सम्पात्प्रदाननिरतां भुवनेश्वरीं त्वां शम्भुज्जपारुचमपार कृपामुपासे आरूढतुङ्गतुरगां मृदुबाहुवल्लीम् आरूढपाशश्रीनिवेत्रलतां त्रिनेत्राम् आरोपितामखिलसन्वनने प्रगल्भाम् आराधयामि भवतीं मनसा मनोन्याम् कर्मात्मिके जय जयाखिलधर्ममूर्ते चिन्मातृके जय जय त्रिगुणस्वरूपे कल्माषघर्मपिशूनान् करुणामृतार्द्रैः सम्मार्ज्य सम्यगभिषिञ्च दृगञ्चलैर्नः षण्णामसि त्वमधिदैवतमक्षराणां वर्णत्रयोदितमनुप्रकृतिस्त्वमेव त्वन्नाम विश्वमनुशक्तिकलं त्वदन्यत्
किन्नाम दैवतमिहास्ति समस्तमूर्ते या कापि विश्वजनमोहनदिव्यमाया श्रीकामवैरिवपुरर्धहरानुभावा प्राकाश्यते जगदधीश्वरि सा त्वमस्मान् मूकाननन्यशरणान् परिपाहि दीनान् कर्त्रे नमोऽस्तु जगतो निखिलस्य भर्त्रे हर्त्रे नमोऽस्तु विधिविष्णुहरात्मशक्त्यै भुक्त्यै नमोऽस्तु भुवनाभिमतप्रसूत्यै मुक्त्यै नमोऽस्तु मुनिमण्डलदृश्यमूर्त्यै षड्वक्त्रहस्तिमुखजुष्टपदस्य भर्तुः इष्टोपगूहनसुधाप्लुतमानसस्य दृष्ट्या निपीयवदनेन्दुमदक्षिणाङ्के तुष्ट्या स्थिते वितरदेवि दयावलोकान् यत्नान्तरं भवितृभूतभवं मया यत् स्वप्नप्रजागरसुषुप्तिषु वाङ्मनोऽङ्गैः नित्यं त्वदर्चनकलासु समस्तमेतत् भक्तानुकम्पिनि ममास्तु तव प्रसादात् स्वाहेति सागरसुतेति सुरापगेति व्याहाररूपसुषमेति हरिप्रियेति नीहारशैलतनयेति पृथक् प्रकाश रूपां परेश महिषीं भवतीं भजामः हारस्फुरत्कुचगिरे हरजीवनाथे हारिस्वरूपिणि हरिप्रमुखाभिवन्द्ये हेरम्बशक्तिधर नन्दिनि हेमवर्णे हे चण्डि हैमवति देवि नमो नमस्ते ये तु स्वयंवरमहास्तव मन्त्रमेतम् प्रातर्नरास्तकलसिद्धिकरं जपन्ति भूतिप्रभावजनरञ्जनकीर्तिसौन्दर्य आरोग्यमायुरपि दीर्घममीलभन्ते शतक्रतुप्रभृत्यमर्त्यतत्यभिप्रणत्युपरमप्रसृत्वरस्मितप्रभाञ्चितास्य पङ्कजे हरप्रिये वरप्रदे धराधरेन्द्रकन्यके हरिद्रया समन्विते दरिद्रतां हरद्रुतम् इति श्रीदुर्वासमुनिविरचितम् श्रीस्वयंवरा पार्वती मन्त्रमाला स्तोत्रम् समाप्तम्।